सस्पिञ्जरः यत्विषीमदेवधीनाम्बुदये नमो नमो बब्लुषाय विव्याधिनेन्नानाम्बुदये नमो नमो हरिकेशायोपभीतिने पुष्टानाम्बुदये नमो नमो भवस्य हेत्यजगदाम्बुदये नमो नमो रुद्राय तदाविने क्षेत्राणाम्बुदये नमो नमः सूदाय हन्ध्यायवनानाम्बुदये नमो नमः रोहितायस्तपदये वृक्षाणाम्बुदये नमो नमो मन्द्रणे वाणिजाय कक्षाणाम्बुदये नमो नमो भुवन्तये वारवस्कृतायोषधीनाम्बुदये नमो नमः उच्चैर्घोषाय ग्रन्थये देवद्दीनाम्बुदये नमो नमः कृष्णवेदाय दावदे सद्वनाम्बुदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम्बुदये नमो नमः ककुभाय निषङ्गिने स्तेनानाम्बुदये नमो नमो निषङ्गन शुद्धिमते तस्कराणाम्बुदये नमो नमो वञ्जते परिवञ्जते स्तायूनाम्बुदये नमो नमो निचेरवे परिचरायारण्यानाम्बुदये नमो नमः स्रगाविभ्यो युगागुंसद्भ्योमुष्णदाम्बुदये नमो नमो श्रीमद्भ्यो नक्तं चरभ्यः प्रग्रन्थानाम्बुदये नमो नमः उष्णीषिणे गिरिजराय कुल्लुञ्चानाम्बुदये नमो नमः इषुमद्भ्यो तन्वाविभ्यः नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यः नमो नमः आयच्छभ्यो